ಶ್ರೀ ಶಿವಸಹಸ್ರನಾಮವನ್ನು ಅರ್ಥ ಸಹಿತ ತಿಳಿದು ಕಲಿತಾ ಇದ್ದೀವಿ ಈಗಾಗಲೇ ಕೊನೆಯ ಹಂತಕ್ಕೆ ಬಂದಿದ್ದೀವಿ ಅಂತ ಹೇಳ್ಬೋದು ಈ ಶಿವ ಹೇಳೋದ್ರಿಂದ ಒಳ್ಳೆಯದು ಅಂತ ನಾವು ಈಗಾಗಲೇ ತಿಳ್ಕೊಂಡೀವಿ ಅರ್ಥ ತಿಳಿತಾ ಇದ್ದೀವಿ ಅರ್ಥ ಸಹಿತ ಕಲಿತಾ ಇದ್ದೀವಿ ಇನ್ನು ಕೊನೆಯ ಹತ್ತು ಶ್ಲೋಕಗಳನ್ನು ಕಲಿತಾ ಹೋಗೋಣಂತೆ ನೂರ ಎಪ್ಪತ್ತ ಒಂದನೇ ಶ್ಲೋಕ स्तवमेतं भगवतो स्तवमेतं भगवतो ब्रह्मा स्वयमधारयत् ब्रह्मा स्वयमधारयत् गीयते च स बुद्ध्येष्ट गीयते च स बुध्येत गीयते च स बुध्येत ब्रह्मा ब्रह्माशङ्करसन्निधौ ब्रह्माशङ्करसन्निधौ स्तवमेतं भगवतो ब्रह्मा स्वयमधारयत् गीयते च स बुद्ध्येत ब्रह्माशङ्करसन्निधौ इदं पुण्यं पवित्रं च इदं पुण्यं पवित्रं च सर्वदा पापनाशनं सर्वदा पापनाशनं योगदं मोक्षदं चैव योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा स्वर्गदं तोषदं तथा इदं पुण्यं पवित्रं च सर्वदा पापनाशनं योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा एवमेतत्पठन्ते य एवमेतत्पठन्ते य एकभक्त्या तु शङ्करम् एकभक्त्या तु शङ्करं या या गतिस्साङ्ख्ययोगानां व्रजन्त्येतां गतिं तदा व्रजन्त्येतां गतिं तदा एवमेतत् पठन्ते येकभक्त्या तु शङ्करं या गतिस्साङ्ख्ययोगानां व्रजन्त्येतां गतिं तदा स्तवमेतं प्रयत्नेन स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ सदा रुद्रस्य सन्निधौ आब्जमेकं चरेद्भक्तः अब्जमेकं चरेद्भक्तः प्राप्नुयादीप्सितं फलं प्राप्नुयादीप्सितं पलं स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ आब्दमेकं चरिद्भक्तः प्राप्नुयाद्दीप्सितं फलम् एतद्रहस्यं परमं एतद्रहस्यं परमं ब्रह्मणो हृदि संस्थितं ब्रह्मणो हृदि संस्थितं ब्रह्मा प्रोवाच शक्राय ब्रह्मा प्रोवाच शक्राय शक्र मृत्यवे शक्रप्रोवाच मृत्यवे एतद्रहस्यं परमं ब्रह्मणो हृदि संस्थितं ब्रह्मा प्रोवाच शक्राय शक्रप्रोवाच मृत्यवे मृत्युप्रोवाच रुद्रेभ्यो मृत्युप्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तण्डिमागमत् रुद्रेभ्यस्तण्डिमागमत् महता तपसा प्राप्तः महसा तपसा प्राप्तः तण्डिना ब्रह्मसद्मनी तण्डिना ब्रह्मसद्मनी मृत्युप्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तण्डिमागमत् महता तपसा प्राप्तः तण्डिना ब्रह्मसद्मनी तण्डिः प्रोवाच शुक्राय तण्डिः प्रोवाच शुक्राय गौतमाय च भार्गवः गौतमाय च भार्गवः वैवस्वताय मनवे वैवस्वताय मनवे गौतमः प्राह माधव गौतमः प्राहमादव तण्डिप्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राहमादव नारायणाय साध्याय नारायणाय साध्याय समाधिष्ठाय धीमते समाधिष्ठाय धीमते यमायप्राह भगवान् यमायप्राह भगवान् साध्यो नारायणोच्युतः साध्यो नारायणोच्युतः नारायणाय साध्याय समाधिष्ठाय धीमते यमायप्राह भगवान् साध्यो नारायणोच्युतः नाचिकेताय भगवान् नाचिकेताय भगवान् अहवैवस्वतोयमः यमः मार्कण्डेयाय वार्ष्णेय मार्कण्डेयाय वार्ष्णेय नाचिको नाचिकेतोभ्यभाषता नाचिकेतोभ्य नाचिकेताय भगवान् अहवैव यमः मार्कण्डेयाय वार्ष्णेय नाचिकेतोभ्य भाषत मार्कण्डेयान्मया प्राप्तो मार्कण्डेयान्मया प्राप्तो नियमेन जनार्दन नियमेन जनार्दना, जनार्दना। तवाप्यहमहमित्रज्ञा तवाप्यहममित्रज्ञा तवाप्यहममित्रज्ञा स्तवं दद्यां ह्यविश्रुतं स्तवं दद्यां ह्यविश्रुतं मार्कण्डेयान्मया प्राप्तो नियमेन जनार्दना तवाप्यहममित्रज्ञा स्तवं दद्यां ह्यविश्रुतं स्वर्ग्यमारोग्यमायुष्यं धन्यं वेदेन सम्मितम् धन्यं वेदेन संमितं नास्य विघ्नं विकुर्वन्ति नास्य विघ्नं विकुर्वन्ति दानवायक्षराक्षसाः दानवायक्षराक्षसाः स्वर्ग्यमारोग्यमायुष्यं धन्यं वेदेन संमितं नास्य विघ्नं विकुर्वन्ति दानवायक्षराक्षसाः अरे नूरा एरने श्लोक पिशाचा विशाचाया तो धान व गुह्यबुजग अपि अ पटेत शुचि पार्थ यह शुचि पार्थ ब्रह्मचारी जितेन्द्रिय ब्रह्मचारी जितेन्द्रिय अभग्नयोगो वर्षं तु सोष्वमेधफलं लभेत् सोष्वमेधफलं लभेत् पिशाचाया तु दाना वा गुह्यकाबुजगा अपि यः पठेत शुचिः पार्थ ब्रह्मचारी जितेन्द्रियः अभग्नयोगो वर्षं तु सोष्वमेधफलं लभेत् इति श्रीमन्महाभारते अनुशासनिकपर्वणि दानधर्मपर्वणि अष्टचत्वारिंशोऽध्यायः श्रीमहादेवसहस्रनामस्तोत्रं समाप्तम् श्रीकृष्णार्पणमस्तु श्रीशिवार्पणमस्तु ಇಲ್ಲಿಗೆ ಶಿವ ಸಹಸ್ರನಾಮ ಕಲಿಕೆ ಮುಕ್ತಾಯವಾಯಿತು